रक्ताङ्गं रक्तवस्त्रं सिदकुसुमगणे पूजितं रक्तगन्धेः क्षीराब्धो रक्तपीडे सुरतरुविमले रक्तसिंहासनस्थं धोर्विपाशाङ्कुशचेष्टा भयतरमधुलं चन्द्रमौलिं त्रिनेत्रम् ये इच्छार्थमीशं गणपतिमलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपा नमामि ऋणमुक्तये एकाक्षरं हेकदन्तमेघम् ब्रह्मसनातनम् एकमेवादियं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्वं महाबलं महाविघ्नहरं शम्भोर्नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोभवीदं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीदाम्बरं पीदवर्णम् पीदगन्धानुलेपनं पीदपुष्पप्रियं देवं नमामीर्णमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामीर्णमुक्तये कालनेत्रं फालचन्द्रम् पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां य नरह। गणेशकृपया शीघ्रं ऋणमुक्तो भविष्यति